5 6 7 8 9 10 11 12 स्वाहा। विचक्रमे सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात्। सभूमिं विश्वतो वृत्वा अत्यधिष्ठच्छाङ्गुलम् पुरुषयेनं सर्वं यद्भूतं यश्च भव्यम्। அப்படியே வச்சு महिमा अतोऽध्यायायुष्टपूरुषः पादोऽस्य विश्वभूतानि 5 6 வரும். ரெண்டு கலர் மட்டும் கொடுக்கும். यत्पूर्वेण हविषा देवा यज्ञमदन्वत वदन्तो अस्यासि राज्यम् शरद्भिः। நான் பண்றேன். पशुस्थाश्चक्रे वायुयाने आरण्याश्चये तस्मात् सर्वभूतः तस्मात् एकेशोपयातः रामो भजगिरे तस्मात् तस्मात् यत्पुरुषं यदतु परिताव्यकल्पयन् गुणं दिवस्य यौ बाहु बाहुपादाभुषेणे रामस्य मुखमासीत् बाहुराजन्यकृतः पूर्वोदरस्य यद्वैश्यः पद्यागुं सूत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत इन्द्रस्याग्निश्च प्राणात् वायुरजायत आद्यासीदन्तरिक्षं श्रोत्रात् तथा लोकामकल्पयन् ग्रहाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्वमाने सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्साय वदन्वदास्ते राजा पुरस्ताद्य पुरादहार यत्र प्रविद्वान् तमेवं विद्वान् अमृतैव भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते गणाः यत्र पूर्वे साध्याः सन्ति देवाः। அப்புறம் அருகம் அப்புறம் இந்த இது तत्पुरुषस्य विश्वमानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं विद्वान् अमृतैव भवति नान्यः पन्था विद्यते प्रजापतिसरति अन्तः அக்னியில போடும்போது சரி சரி இவர் கையில अमारुषाय ब्राह्मये तस्यैवं ब्राह्मणो विद्यात् तस्य देवाः सम्पदे दीप्यते लक्ष्मी च अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनं व्यापकम् सहस्रशीर्षं देवं विश्वाचं विश्वशम्भुवं विश्वनारायण देवमक्षरं परमपदम् विश्वतः परमं नित्यं विश्वं नारायणगुं हरिम् समपदीपदे नारायणं महादेवं विश्वात्मानं परायणं नारायणं नारायण परः नारायण परो ज्योतिरात्मा नारायणः परः दृश्यते सूर्यदेविः अन्तर्बहिः सर्वं व्याप्त नारायणस्थितः समुद्रे तं विश्वसम्भुवं नाभ्यामुपरितिष्ठते वयं सत्यानीय विश्वस्यायतनमहते सन्तनवं दिलामित्रपत्यागोदन्निवां स्यान्ते सुधिरगों तस्मिन् सर्वं प्रतिष्ठिताम् तस्य मध्ये महारत्निर्विश्वाक्षिर्विश्वतो मुखः नारमचरक्रमिः सन्तापयदिष्टं देवमासादनमत्सकम् तस्य मध्ये मन्दिरिगानियोद्वामपसितः ीरो यदमत्यन्ता मृत्युर्लेखे महास्वः श्रीवासुरवतन्वी वीरावास्यातनोपमा तस्यासियाया मध्ये परमास्मक्षिताः ब्रह्मासशिवस्येन्द्रस्योच्चरः परमास्वरान् परमं सत्यं परमपुरुषं ऊर्ध्वरेकं विरूपाक्षं विश्वरूपाय वै नमः। विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नमो भगवते नारसिंहाय नमस्ते जस्ते आविराविर्भवन् वज्रणग वज्रणग कर्मदासयान् रन्दय रन्दय नमो शक्रसक्स्वाहा अभयम् अभयम् आत्मनि भूयिष्ठाः। ॐ शौ नमः उग्रं वीरं महावीक्षं जलन्तं सर्वदामुखं श्रीमं वीरणं भद्रं मृत्योर्मृत्यु नमाम्यः। वज्रणगाय विद्महे लक्ष्मीनाय धीमहि तन्नो नरसिंहः प्रचोदयात् स्वाहा। ओम नमो भगवते महासुदर्शनाय दीप्ते ज्वालापरीराय सर्वैक्षोभणकराय ब्रह्मणे परञ्ज्योतिषे सहस्राकुम्भत् स्वाहा। ओम नमो भगवते महासुदर्शनाय भोगो सुदर्शदर्शोद दुःखं धारय धारय दुरितं हन हन पापं जग जग भोगं वर्धय वर्धय आयुर्वर्धय वर्धय आरोग्यं कुरु कुरु। ओम ओम राम राम ह्रीं ह्रीं रों रों फट् फट् हन हन पद पद प्रीणय प्रीणय स्वाहा। सहस्रारों भत् स्वाहा। அப்படியே உள்ள போட்டுக்கலாம். 10 நிமிஷம் வாங்கிக்கோ. அப்புறம் கிஷோர் வாங்கிக்கோ 1 நிமிஷம். வாழ மாட்டேன் கீழே வச்சிருப்பான் பரவாயில்ல. எடுத்துட்டு வரா. வெங்கட் சுவாமி. சரி வேணாம் வேணாம் விடுவிடா விளையாட்டம் இல்லை தாட்டு தாட்டு இல்லை பரவாயில்ல ஒன்றும் பிரச்சனை. மைக் கொடுப்பா கொள்ள கொள்ள போடும்பா போடும்பா. எல்லாமே நிறைய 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 நிறைய. दीक्षादिरेदयति सप्तादं प्रतरन्ति सप्तमशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणादीक्षा वरुणे पूर्णाहुतिमुत्तमाञ्जहावे सर्वमै पूर्णाहुतिः सर्वमेवाहुतिः अतो इदं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठते स्वाहा. देवोत्तमा देवता सार्वभौमाय अखिलाण्डकोटि ब्रह्माण्ड नायकस्य गन्ध पुष्प सहित महापूर्णाहुति समर्पयामि नमः स्वाहा. இருக்கட்டும், நம்ம சித்தமானவனை கூட சேர்க்கிறேன். அப்புறம் பண்ணிக்கலாம்ப்பா. கோஷத்தெல்லாம் கொஞ்சம் தனிஞ்ச உடனே கூட நம்ம பண்ணிக்கலாம். மத்தியா இதுல சேர்த்துரும். ஆமா சேர்த்துக்கோ. समस्त हवन कर्मणि कुंभमुखेन प्रवेशयामि. தட்டெல்லாம் ஒண்ணு சேர்த்து, தட்டெல்லாம் எல்லா தட்டையும் ஒண்ணு சேர்த்துருப்பா, எல்லா தட்டையும் ஒண்ணு சேர்த்துருப்பா.